हरिः ओम एतां विष्णुरवे चकरामेत्तरे धानि दधे पदं समूढमस्यापाक्पुंसूरे सवाहा शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले विलेपनार्थे दिव्यचन्दनं त्वाङ्गन्द्रपाखाणं स्वामिन्द्रस्त्वां बृहस्पतिः वामोखधे सोमो राजापितवान् यक्षमादमुच्यत चन्दनं समर्पयामि अक्षण्णमे मातान्तैषवप्रिया अधोखत हस्तोखत सवभानावोऽप्यपराणाविष्ठोयामतीचो जान्वेन्द्रते हरे अक्षदान् समर्पयामि अहिरिव भोगैः प्रचेते बाहुल्याय हेदिं वरे बाधमानः हस्तकणोऽप्यशवाप्पयोणान् पितवान् पुमान् पुमाग्पुंसंवरे पादुप्यशवतः हरिद्रा कुङ्कुमपरिमलद्रव्याणि समर्पयामि अबीरगुलालं समर्पयामि पुष्पसमर्पणम् माल्यादेन सुगन्धेन मालतयादेन वै प्रभो मया हृतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम् पुष्पं समर्पयामि सायंकाले उपहारमहानैवेद्यं निवेदयामि।